शुक्लां ब्रह्मविचारसारपरमा मद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाढ्यन्धकारापहां हस्ते स्फटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिं प्रदां शारदाम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वाहायै सुधायै नित्यमेव नमो नमः। नमो भगवते तुभ्यं वासुदेवाय धीमहि प्रद्युम्नाय निरुद्धाय नमः। शङ्करशरणाय च नमः शङ्करशरणाय च। अथ षड्विंशोत्सवः। नन्देश्वर उवाच शृणुतात प्रवक्ष्यामि शिवस्य परमात्मनः अवतारं परानन्दं वैश्यनाथा वयं मुने। नन्दिग्रामे पुरा कश्चिन् महानन्देति विश्रुता बभूव रवनिता शिवभक्ता सुसुन्दरी महाविभवसम्पन्ना सुधनाढ्य महोज्ज्वला नानारत्नपरिच्छन्ना शृङ्गाररसनिर्भरा सर्वसङ्गीतविद्यासु निपुणातिमनोहरा। तस्या गेयेनां हरिस्सन्ति राज्ञो राजानेव च समानर्थ सदा साम्यं सावेश्या शङ्करं मुदा शिवनाम जपासक्ता भस्मरुद्राक्षभूषण शिवं सम्पूज्य सा नित्यं सेवन्ति जगदीश्वरं ननार्थपरया भक्त्या गायन्ति शिवसदयसः रुद्राक्षरे भूषयित्वैकं मर्कटं चैव कुक्कुटं करतालैश्च गीतैश्च सदा नर्तयति स्म सा नृत्यमानो ततो दृष्ट्वा शिवभक्तिरता च सा वेश्या स्म विहसत्युच्चै प्रेम्णा सर्वसखीयुता। सर्वसखीयुता रुद्राक्षै कृतकेयूरकर्णाभरणमण्डनमर्कटशिक्षया तस्या पुरो नृत्यति बालवत् शिखा सम्बद्ध रुद्राक्ष कुक्कुटकपिना सा नित्यं नर्तनृत्यज्ञ पश्यतां हितमावहन्। एवं सा कुर्वती वेश्या कौतुकं परमादरात् शिवभक्तिरता नित्यं महानन्दभरा भवत्। शिवभक्तिरता नित्यं महानन्दभरा भवति। शिवभक्तिं प्रकुर्वन्त्या वेश्याया मुनिसत्तम बहुकालव्यतीयाय तस्या परमसौख्यतः एकदा च गृहे तस्या वैश्यभूता शिवः स्वयं परीक्षितुं च तद्भावमाचगाम शुभोव्रती त्रिपुण्ड्राविलसद्भालो रुद्राक्षाभरणकृतिः शिवनाम जपासक्तो जटिल शैववे सभृते सबिभ्रद्भस्मनिचयं प्रकोष्ठे वरकङ्कणं महारत्नपरिस्त्रीणं राजते परकौतुकी तमागतं सम्पूज्य सा वेश्या परया मुदा स्वस्थाने सादरं वैश्यं सुन्दरीः न्यवेशयत्। तत्प्रकोष्ठे वरं वीक्ष्य कङ्कणं सुमनोहरं तस्मिन् जातस्प्रिया सा च तं प्रोवाच सुविस्मिता महानन्दोवाच महारत्नमयश्चायं कङ्कणस्त्वत्करे स्थितः मनोहरति मे सद्यो दिव्यस्त्रीभूषणोचितः। नन्देश्वरोवाचेति तां नवरत्नाढ्ये संस्पृहां करभूषणे भिक्षोदारमत्र वैश्य संस्मितं समभासत। वैश्यनाथोवाच अस्मिन् रत्नवरे दिव्ये संस्पृहं यदि ते मनः त्वमेवाधत् स्वसुप्रीत्या मौल्यामस्य ददासि किं। वैश्योवाचायं वयं हि स्वैरचारिण्डो वेश्यास्तु न पतिव्रतास्मत्कुलोचितो धर्मो वेति व्यभिचारो न संशये अद्य तदखिलं चित्तं गृह्णाति करभूषणं दिनत्रयमहोरात्रं पत्नी तव भवाम्यहं। वैश्योवाच तथास्तु यदि ते सत्यं वचनं वीरवल्लभे ददामि रत्नवलयं त्रिरात्रं भव मे वधू एतस्मिन् व्यवहारे तु प्रमाणं शशिभास्करो त्रिवारं सत्यमित्युक्त्वा हृदयं मे
स्पृशा प्रिये वेश्युवाच दीनत्रयमहोरात्रं पत्नी भूत्वा तव प्रभो सह धर्मं चरामीति सत्यं सत्यं न संशयः। नन्देश्वर उवाच इत्युक्त्वा हिमानन्दा त्रिवारं शशिभास्करौ प्रमाणीकृत्य सुप्रीत्या सा तदहृदयमस्पृशदथ तस्यै सवे वैश्यस्तु प्रदत्त्वा रत्नकङ्कणम् लिंगं रत्नमयं तस्यास्ते दत्त्वेदमब्रवीत्। वैश्यनाथ उवाच इदं रत्नमयं लिंगं सैवं मत्प्राणवल्लभं रक्षणीयं त्वया कान्ते गोपनीयं प्रयत्नतः। नन्देश्वर उवाच एवमस्तु इति सा प्रोच्य लिङ्गमादाय रत्नदं नाट्यमण्डपिका मध्ये निधाय प्राविशत् गृहं। सा तेन सङ्गता रात्रौ वैश्येन विटधर्मिणा सुखं सुस्वापपर्यङ्के मृदुतल्पोपशोभिते। ततो निशीथसमये मुने वैश्यपतिक्षया अकस्मादुत्थिता वाणी नित्यमण्डपिकान्तरे महाप्रज्वलितो बहिनी सुसमीर सहायवान् नाट्यमण्डपिकां तात तामेव सहसा वृणोते। मण्डपे दह्यमाने तु स श्रुताय सम्भ्रमात् मर्कटं मोचयामास सा वेश्य तत्र बन्धनात्। स मर्कटो मुक्तबन्धः कुक्कुटेन मत्सहा मुना भिया दूरं हि दुद्राव विधूयाग्निकणान् बहून्। स्तम्भेन सह निर्दग्धं तल्लिङ्गं सकले कृतं दृष्ट्वा वेश्य स वैश्यश्च दुरन्तं दुःखमापतुः। दृष्ट्वा ह्यात्मसमं लिङ्गं दग्धं वैश्यपतिस्तदा ज्ञातुं तद्भावमन्तस्तं मरणाय मतिं ददे। निविशेति तरां खेदद वैश्यस्तामाह दुःखितं नानानीलो महेशा न कौतुकान् नरदेहवान्। वैश्यपतिरुवाच शिवलिङ्गे तु निर्भिन्ने दग्धे मत्प्राणवल्लभे तत्यमस्मिन् सन्देहो नाहं जीवितुमुत्सहे। चीतां कारय मे भद्रे सुभृतैस्त्वं वरेर्लघु शिवे मनः समावेश्य प्रवेक्ष्यामि हुतासनं। यदि ब्रह्मेन्द्रविष्णुनाद्या वारयेयुः समेत्य मां तथाप्यस्मिन् क्षणे भद्रे प्रविशामि त्यजाम्यसु। नन्देश्वरोवाच तमेवं दृढनिर्बन्धं सा विज्ञाय सुदुःखिता सौहृत्यैः कारयामास चितां स्वभवनाद्वहि। ततः स वैश्य शिव एक एव प्रदक्षिणीकृत्य समेतमग्निं बिभेष पश्चात् सुनरेषु धीरासौ कौतुकी सङ्गतिभावमित्सु। दृष्ट्वा सा तद्गतिं वेश्या महानन्दातिविस्मिता अनुतापं च युवती प्रप्रेदेयि मुनिसत्तमा। अथ सा दुःखिता वेश्या स्मृत्वा धर्मं सुनिर्मलं सर्वान् बन्धुजनान् बभासे करुणं वचः। महानन्दोवाच रत्नकङ्कणमादाय मया सत्यमुदाहृतं दिनत्रयमहं पत्नी वैश्यस्यामुच्य सम्मता। कर्मणा मत्कृतेनायं मृतो वैश्यशिवव्रती तस्मादहं प्रवेक्ष्यामि सहानेन सुतासनं। स्वधर्मचारिणीत्युक्तमाचार्यैः सत्यवादिभिः एवं कृते मम प्रीत्या सत्यं मयि न नश्यतु। सत्याश्रया परो धर्मः सत्येन परमागति सत्येन स्वर्गमोक्षौ च सत्ये सर्वं प्रतिष्ठितं। नन्दीश्वरोवाच इति सा दृढनिर्बन्धा वार्यमाणापि बन्धुभिः सत्यलोपभिया नारी प्राणं त्यक्तुं मनो ददे। सर्वस्वं द्वैतमुखेभ्यो दत्त्वा ध्यात्वा सदाशिवं तमग्निं त्रिपरिक्रम्य प्रवेशाभिमुखीह बुधे। तां पतन्तीं समिद्धेग्नौ स्वपदार्पितमानसां वारयामास विश्वात्मा प्रादुर्भूत स वै शिवः। सा त्वं विलोक्य देवदेवं त्रिलोचनं चन्द्रकलावतंसं शशाङ्कसूर्यानलकोटिभासं स्तब्धेव भीतेव तथैव तस्थौ तां विह्वलं सुवित्रस्तं वेपमानं जडीकृतां क्षमाश्वास्य गलदबाष्पं करो धृत्वा प्रविदवत शिव उवाच सत्यं धर्मं च धैर्यं च भक्तिं च मयि स्थलं परीक्षितुं त्वत्सकाशं वैश्यो भूत्वाहमागतः। माययाग्निं समुद्दीप्य दग्धं ते नाट्यमण्डपं दग्धं कृत्वा रत्नलिङ्गं प्रविष्ट्वा मुतासनं सा त्वं सत्यमनु स्मृत्या प्रविष्टाग्निमया सह अतस्ते सम्प्रदास्यामि भोगां स्त्री दश दुर्लभान् यद्यदिच्छसि शुश्रोणि तदेव हि ददामि ते। त्वद्भक्त्याहं प्रसन्नोऽस्मि तदवादेयं न विद्यते। नन्दीश्वरोवाचेति ब्रुवति गौरी से शङ्करे भक्तवत्सले। महानन्दा च सा वेश्या शङ्करं प्रतिवाच तवेश्योवाच न मे वाञ्छास्ति भोगेषु भूमौ स्वर्गरसातले तव पादाम्बुजस्पर्शादन्यत् किञ्चिन्न कामये। न कामये एमे भृत्या सदास्यस्त एतान्ये मम बान्धवाः सर्वे त्वद्दर्शनपरास्त्वयि सन्न्यस्तवृत्तयः सर्वान् तन्मया सार्धं निनीयात्मा परं पदम्।
पुनर्जन्मभयं घोरं विमोचय नमोऽस्तु ते नन्देश्वरवाच तस्यावतनं प्रतिनन्द्य महेश्वर ता सर्वाश्च तया सार्धं न्यायस्वं परं पदं वैश्यनाथवतारस्ते वृत परमो मया महानन्दसुखकरो भक्तानन्दप्रदः सदा इदं चरित्रं परमं पवित्रं सतां च सर्वप्रथमासु दिव्यं शिवावतारस्य विशाम्पदने महानन्दामः सौख्यकरं विचित्रमिदं यः श्रुयात् भक्त्या श्रावयद्वा समाहितः चवतेन सुधर्मात् सा परत्र लभते गतिं जय श्री शिवमहाप्राणे तृतीयमृतरुद्रसमेतायं वैश्यनाथावय शिवावतारव्रणं नाम षड्विंशपारायण श्रीहरये नमः। मन्दारमाला कुलितालकायै कपालमालङ्कृतशेखराय दिव्याम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय। अतः सप्तविंशोत्सवः नन्दीश्वरवाच श्रेणुतात प्रवक्ष्यामि शिवस्य परमात्मनः द्विजेश्वरावतारं च सशिवं सुखदं सतां यपूर्वं वर्णितस्तात भद्रायुर्नृपसत्तम यस्मिन् ऋषभरूपेणानुग्रहं कृतवान् शिवः तद्धर्मशिवरीक्षार्थं पुनराविर्बभूव स द्विजेश्वरस्वरूपेण तदेव कथयाम्यहं ऋषभस्य प्रभावेण शत्रुञ्जयत्वरणे प्रभो प्राप्तसिंहासनस्तात् भद्रायुः सम्बभूवः चन्द्रागदस्य तनया सीमन्तिन्यः सुवाङ्गजा पत्नी तस्य भवद ब्रह्मन् सुसाद्विकृतिमालिनी सभद्रायु कदाचित् स्वाप्रियया गहनं वनं प्राविशत संविहारार्थं वसन्तसमये मुने अतः तस्मिन् वने रम्ये विदहार स भूपतिः शरणागतमा पालिन्या तया स्वप्रियया सह अथ तद्धर्म दृढतां प्रतीक्षन् परमेश्वरलीलं चकार तत्रैव शिवया सह शङ्कर शिवा शिवसभूतो बहु तद्वने द्विजदम्पती व्याघ्रं मायामयं कृत्वा विर्भूतौ निजलीलया अथा विदूरे तस्यैव द्रवन्तौ वयविह्वलो अन्वयमानो व्याघ्रेण रुदन्तौ तौ बभूवतु अथ विद्धौ च तौ तादभद्रायुः स महीपति तदर्शक्रन्दमानो हि शरण्यसद्रियर्षभः अथ तौ मुनिसार्दूलस्वमाया द्विजदम्पती भद्रायुः महाराज मुचतुर्वयविह्वलो द्विजदम्पती उचतु पाहि पाहि महाराज न भुवो धर्मवित्तम एषा यातिथार्दूलो जग्धूमावं महाप्रभो एषिंस्रः कालसमः सर्वप्राणिभयङ्करः यावन्न खादति प्राप्य तावन्नो धर्म रक्षधर्मविद्य नन्दीश्वरवाच इत्थमाक्रन्दितं श्रोता तयोः सन्निपतेश्वरः अतिशीघ्रमहावीरः स यावदनुराधते तावद् वेतसार्दूलत्वरमाणोतिमायिकः स तस्य द्विजवर्यश्च मध्यजाग्राहतां वधूं येनाथनाथ एकान्तः सम्भोः जगद्गुरो इति रोरूप्यमानां तं व्याघ्रोजग्रासभीषण तावत् स राजनिशितैर्भल्लैर्व्याघ्रं ताडयते न स तैरे बिभ्यते किञ्चिद् गिरीन्द्रैव वृष्टिभिः स शार्दूलो महासत्वराज्ञः स्वैरकृतव्यः बलादाकृत्यतां नारीमपाक्रामत सत्वरा व्याघ्रेणापहृतां नारीं वीक्ष्यभिप्रोतिभिः स्मितः लौकिकीं गतिमाश्रित्य रुरोधाति मुहुर्मुहुर्स्थित्वा चिरकालं च स विप्रोमायेश्वरः भद्रायुः महीपालं प्रवाच महदारकः द्विजेश्वर उवाच राजन् कुते महस्त्राणि कुते त्राणं महद्धनुः कुते 12,000 महानागायुतं बलं किं ते खड्गेन संख्येन किं ते मन्त्रास्त्रविद्यया किं सत्त्वेन महस्त्राणं किं प्रभावेण भूयसा तत्सर्वं विफलं जातं यच्चान्यत् त्वयि तिष्ठति यस्त्वं मनुकसंघातं न निवारयितुं च महच्छत्रस्यायं परो धर्मोचता च परिरक्षणं तस्मिन् कुलोचिते धर्मे नष्टे त्वज्जीवितेन किम् आतानं शरणाप्तानं त्राणं कुर्वन्ति पार्थिवाः प्राणैरर्थैश्च धर्मज्ञास्तद्विना च मृतोपमाः आर्तत्राणविहीनानं जीवितान् मरणं वरं धनिनं दानहीनानं गार्हस्थ्यादेवीक्षुता वरं विशासनं प्रागेर्वरमङ्हि प्रवेशनं कृपणानामनाथानं दीनानामपरक्षणाद् नन्दीश्वरवाचयितं विलपितं तस्य स्ववीर्यस्य च गरणं निशम्य नृपतिः शोकादात्मन्येवमचिन्तयतहो मे पौरुषं नष्टमद्य देव विपर्ययात् अद्य कृतिश्च मे नष्टः पातकं अप्राप्तमोत्कटम् धर्मः कुलोचितो नष्टो मन्दभाग्यस्य दुर्मते नूनं मे सम्पदो राज्यमायुष्यं क्षयमेष्यति अद्य चैनं द्विजन्मानं दारं सुतार्जितम् अथ शोकं करिष्यामि दत्त्वा प्राणान् ते प्रियान् इति सञ्चिन्त्य मनसा सभद्रायुर्निपोत्तमः पतित्वा पादयोस्तस्य बभासे परिशान्त्वयन् भद्रायुरुवाच कृपां कृत्वा मयि ब्रह्मक्षत्रबन्धो हतोजसे शोकं त्यज महाप्राज्ञ दास्याम्यद्य तु वाञ्छितम् इदं राज्यमियं राज्ञी मामेदं च कलेवरं त्वदति
धीरमिदं सर्वं किं ते विलसितं वरं ब्राह्मण उवाच किमादर्शेन चान्दस्य किं गृहैर्वैक्षजीविनः किं पुस्तकेन मूढस्य निस्त्रैकस्य धनेन किम् अतोऽहं हतपत्नीको भुक्तभोगो न करिष्यति इमां तवाग्रमहिषीं कामये प्रीयतामिति भद्रायुरुवाच दाता दशान्तवित्तस्य राज्यस्य गजबाधिनाम् आत्मदेहस्य कस्यापि कलत्रस्य न करेचिदे परदारोपभोगे नेत्पापं समुपादितं तत् न तत्थालयितुं शक्यं प्रायश्चित्तैः सतैरपि ब्राह्मण उवाच आस्तं ब्रह्मपदं घोरमपि मध्य निसेवणं तपसा पदमिष्यामि किं पुनः पारदारिकं तस्मात् प्रयच्छ भार्यां स्वामिमां कामो न मे परः आरक्षणाद् भयार्तानं गन्तासि निरयं ध्रुवं नन्दीश्रुवाच इति विप्रगिराभिः चिन्तयामास पार्थिव आरक्षणान् महापापं पत्नीदानं ततो वरम् अतः पत्नीं द्विजाग्र्याय तत्त्वान्यमुक्त किल विसः सद्यो बहिनीं प्रवेक्ष्यामि कृती च विदिता भवेत् इति निश्चित्य मनसा समुज्ज्वाल्य हुतासनतमाव्यद्विजं चक्रे पत्नीदानं सौदकं स्वयं स्नातसूर्यभूत्वा प्रणम्य विविधेश्वरं तमग्निं त्रिपरिक्रम्य शिवं दद्युः समाहिता तमथाग्निं पतिष्यन्तं शुपदा सक्तचेतसं प्रतिष्ठितविश्वैश्च प्रादुर्भूतद्विजसुरतामीश्वरां पञ्चमुखं त्रिनेत्रं पिनाकिनं चन्द्रकलापतं सं प्रलम्ब पिङ्गां सुजटाकलापं मध्याह्न सदभास्करकूटितेजसं मृडालगौरं गजचर्मवाससं गङ्गातरङ्गोक्षितमौलिदेशकं नागेन्द्रहारबलिकण्ठभूषणं किरीटकाञ्चङ्गदकङ्कणोज्ज्वलं शूलाशिखट्वाङ्गकुठारचर्मा मृगाभयाष्टाङ्गपिनाकहस्तं वृषोपरिष्टं सिद्धिकण्ठभूषणं प्रभूतमग्रे सनृपो ददश ततुम्बरद्रुतं पितृदिव्य कुसुमवृष्टया प्राणे देवतुर्याणि दिव्यसनतुर्जगुः तद्राजग्मुस्तु यमाना हरिब्रह्मा तदासुरा इन्द्रादयो नारदाद्य मुनयसा परेऽपि च तदुत्सवमहानासि तत्र भक्तिप्रवर्धन सदी पश्यति भूपाले भक्तिनमृकृताञ्जलौ तद्दर्शनानन्दविद्रीम्भिताशयः प्रवृद्धभस्वाम्बुविलिप्तगात्र प्रहिष्टरोमा सहितद्गदाक्षरस्तुष्टावगिरिभिर्मुकुलीकृताञ्जलि ततः स भगवान् राज्ञा संस्तुतपरमेश्वर प्रसन्न सह पार्वत्या तमुवाच दयानिधि राजंस्ते परितुष्टोऽहं भक्त्या त्वद्धर्मतोऽधिकं वरं ब्रूहि सपत्नीकं प्रयच्छामि न संशयः तव भावपरीक्षार्थं द्विजो भूत्वा अहमागता व्याघ्रेणया परिग्रहता साक्षाद्देवी शिवा सा व्याघ्रो मायामयो यस्ते शरैरक्षत विग्रह धीरतां द्रष्टुकामस्ते पत्नीं याचितवानहं नन्देश्वर उवाचित्यकर्णप्रवरवाक्यं सभया भद्रायुर्महीपति पुनः प्रणम्य संस्तूय स्वामिनं नतको ब्रवीद् भद्रायुरुवाच एकैव वरुणाथ यद्भवान् परमेश्वर भवतापप्रतप्तस्य मम प्रत्यक्षतां गतः यद्ददासि पुनर्नाथ वरं स्वकृपया प्रभु मृडेऽहं परमं त्यक्तो वरं हि वरदर्शवाद् भद्रबाहु पितामेहि सपत्नीको महेश्वर सपत्नीकस्त्वं नाथ सदा त्वत्पादसेवक वैश्यपद्मा कुरु नाम सत्पुत्र सनया विध सर्वनेतरमहिषान् सदा त्वं पार्श्वज्ञान कुरु नन्दीश्वर उवाच अथ राज्ञी च तत्पत्नी प्रमत्ता कीर्तिमालिनी भक्त्या प्रसादिगिरिसमयाच परमोत्तमं राज्ञोवाच चन्द्राङ्गद मम पिता माता सीमन्तिनी समेतयोर्याति महादेव त्वत्पार्श्वे सन्निधिं मुदा नन्दीश्वर उवाच एवमस्तु इति गौरी सप्रसन्नो भक्तवत्सलः तयोर्कामं दत्त्वा क्षणानन्तरहितो भवति भद्रायुरपि सुप्रेत्या प्रसादं प्राप्य शूलिनः सहित कीर्तिमालिन्यं बभूजे विषयान् बहून् कृत्वा व्रसायुतं राज्यमभ्याहत पराक्रमराज्यं विक्षेप्य तनये जगाम शिवसन्निधिं चन्द्राङ्गदोऽपि राजेन्द्रो राज्ञी सीमन्तिनी च सा भक्त्या सम्पूज्य गिरिशं जग्मतु साम्बं पदं द्विजेश्वरावतारस्ते वर्णितः परमो मया महेश्वर च भद्रायु परमानन्ददः प्रभु इदं चरित्रं परमं पवित्रं शिवावतारस्य पवित्रकृते द्विदेशसंज्ञा च महाद्भुतं हि शृण्वन् पठन् सम्पदं प्रयाति य इदं शृण्वन् नित्यं श्राविद्वत् समाहितः न स्तोतति स्वधर्मात् स परत्र लभते गतिम् परत्र लभते गतिं श्रीशिवमहापुराणतृतीयं शतरुद्रसंहितां द्विदेशाख्य शिवावतारवर्णनं नाम सप्तविंशोपारायण श्रीहरिर्माताष्टविंशोत्सवः नन्दीश्वर उवाच शृणु प्राज्ञ प्रवक्ष्यामि शिवस्य परमात्मनावतारं परानन्दं यतिनाथ वयं मुने अर्बुदाचलसङ्गे तु पर्वते विल्लभं सदाहुकसतभ्यासि वसति स्म मुनीश्वरः सपत्नी अहुका नाम बभूव किल सुब्रता उवावपि महाशैवास्तां तौ शिवपूजकौ कस्मिंश्चित् समये विल्ल शिवभक्तिरतः सदा आहारार्थं सपत्न्या स सुदूर
दूरं सगतो मुनि एतस्मिन्नन्तरे तत्र गेहे विल्लस्य शङ्कर भूत्वा यति बभूव सायं परीक्षार्थं समाययु तस्मिन्नवसरे तत्र जगाम सगृहाधिपः पूजनं च यति सस्य चकार प्रेमतः सुधि तद्भावच परीक्षार्थमेति रूपस्य शङ्करः महालीलाकरः प्रेत्याभीतं प्रोवाच दीनगी यतिनाथ उवाचाद्य स्थलं निवासार्थं देहि मे प्रातरे बहिः यास्यामि सर्वथा भिल्ल स्वस्ति या स्यात् तव सर्वदा भिल्ल उवाच सत्यं प्रोक्तं त्वया स्वामी शृणु मदवचनं च ते अतिस्वल्पं स्थलं मे हि स्यान्निवास कथं तव नन्दीश्वर उवाच इत्युक्तः स यतिस्तेन गमनाय मतिं दधे तावद्भिल्या वचः प्रोक्तं स्वामिनं संविचार्य वै भिल्युवाच स्वामिन् देहि यते स्थानं विमुखं कुर्मातिथिं गृहधर्मं विचार्य त्वमन्यथा धर्मसंशय स्त्रीयतां ते गृहाभ्यन्तः सुखेन यतिनं सह अहं बहिः स्थितिं कुर्यादमायुधानि म्रियन्त्यपि नन्दीश्वर उवाच तस्यास्तदवचनं श्रुत्वा भिल्ल्या धर्मान्वितं शिवं स्वपत्न्या मनसा तेन भिल्लेन च विचारितं श्रिया बहिः च निष्कास्य कथं स्तेयं मया गृहे यतेरन्यत्र गमनमधर्मकरमात्मनः द्वयमप्युचितं नैव सर्वदा गृहमेधिनः यद्भावि तद्भवेदेव मया स्तेयं गृहाद् वै त इत्याग्रहं तदा गृहीत्वा गृहान्तस्थाप्य तौ मुदा स्वायुधानि संस्थाप्य भिल्लोतिष्ठत् गृहाद् वै रात्रौ तं पशवः क्रूरा हिंसका समपीडयन्तेनापि च यथाशक्तिः कृत्वा यत्नुमहांस्तदा एवं यत्नं प्रकुर्वाणः स विल्लो बलवानपि प्रारब्धात् प्रेरितैर्बलादासीत् स भक्षितः प्रातरुत्थाय स यत्रे दृष्ट्वा हिंस्त्रैश्च भक्षितं भिल्लम्बनेतरं तं वै दुःखितो भूदतीवहि दुःखितं तं यतिं दृष्ट्वा भिल्ली सा दुःखितापि धैर्यात् स दुःखं सम्मत्य वचनं चेदमब्रवीत् भिल्युवाच किमर्थं क्रियते दुःखं भद्रं जातं यतेदु न धन्योऽयं कृतवत् कृतकृत्य चेज्जातु मृत्युरित्रिसहं चैनं गमिष्यामि भस्म भूत्वा न लेयते सीतां कारेषु प्रेत्यास्त्रीणां धर्मसनातनेति तद्वचनं श्रुत्वा हितं मत्वा स्वयं यति सीतां व्यरतयत् सा हि प्राविवेश स्वधर्मतः तस्मिन्नन्तरे साक्षात् पुरः प्रादुरभूत् शिवा धन्ये धन्ये ते प्रेत्या प्रशंसंस्तां हरो ब्रवीजर उवाच वरं ब्रूहि प्रसन्नोऽस्मि त्वदाचरणतो नगे तवादीयं न वे किञ्चिदवस्योऽहं ते विशेषधनन्दीश्वर उवाच तत्रुत्वा सम्मुवचनं परमानन्ददायकं सुखं प्राप्तुं विशेषेण न किञ्चित् स्मरणं ययुतस्यास्तदे गतिमालक्ष्य सुप्रसन्नो हरो भवते उवाच च पुनः सम्भ्रवरं रोहिति तां प्रभु शिवोवाचायं यति समद्रूपं स्वरूप भविष्यति परजन्मनि वां प्रेत्या संयोगं करारयिष्यति विल्लश्च वीरसेनश्च नैः सदे नगरे वरे महान् पुत्रो नाम भविष्यति न संशयः त्वं सूताभिमराजश्च वैदर्भिनगरे दमयन्ती च विख्याता भविष्यसि गुणान्विता युवां च वमिलित्वा च राजभोगं सुविस्तरं मुक्ता मुक्तिं च योगीन्द्रैर्लाप्स्यते दुर्लभां ध्रुवं नन्दीश्वर उवाच इत्युक्त्वा च स्वयं सम्मुरलिङ्गरूपो भवत् तदा तस्मात् न चलितो धर्मदचले स इति स्मृतः सभिल्लाहुकश्चापि वीरसेन स्तो भवतैः सदेनगरे दात नलनाम महानृप आहुकसः भीमस्य तनया भवति वैदर्भिनगरे राज्ञो दमयन्ती इति विश्रुता यति नाथाह्वय सोऽपि हंसरूपो भवति विवाहं कार्यमास दमयन्त्या नलेन वै पूर्वसत्काररूपेण महापूर्णेन शङ्करहंसरूपं विधायैव ताभ्यं सुखमदात् प्रभु शिवो हंसावतारो हि नानावार्ताभिचक्षण दमयन्त्यानलस्यापि परमानन्ददायकेन चरेतरं परमं पवित्रं शिवावतारस्य पवित्रकृते यति ससङ्गस्य महाद्भुतं हि हंसावयस्यापि विमुक्तिदं हि यति स ब्रह्मसंसाख्यावतारचरितं सोमश्रया श्रावेद्यो हि स लभेत परं गतिम् इदमाख्यानमनघं सर्वकामफलप्रदं स्वर्गीयमस्य समायुषं भक्तिवरधनमुत्तमं श्रुत्वैतच्चरितं समूरयति हंसस्वरूपयोः यः सर्वसुखं मुक्ता सोन्ते शिवपुरं व्रजते जय जय श्री शिवमहाप्रार्थ्यते हंसतरुतसमितां यतिनाथ ब्रह्मा हंसाभूय शिवावतारचरितवर्णनं नाम अष्टाविंशपारायण श्रीहरे नमः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय श्रीकृष्णाय वयं नमः मन्दारमाला कुलितालकायै कपालमालाङ्गतशेखराय दिव्यम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय नमः शिवाय च नमः शिवाय साम्ब सदाशिव भगवान को जय हो शिव महापुराण को जय हो ध्यायन् नित्यं महेशं रजते गिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परसमृगवरावीत्यस्तं प्रसन्नं पदमासीनं समन्तास्तुतमरगणैर् व्याघ्रकृतिं वसानं विश्वाद्यं विश्ववन्दं निखिलभयहरं पञ्चवक्रं त्रिनेत्रम्।